श्रीराम सहस्रनाम स्तोत्रम ध्यानम लोकाभिरामं रणरंगधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। श्रीरामचन्द्राय नमः। ध्यानं समर्पयामि। ब्रह्मोवाच अथ त्रयोदशतमे दिने नाम विघित्सया कुमाराणां सुजनुषां परमायुश्चिकीर्षया वसिष्ठो वंशपौरौधाः मुदा युक्तः समाययौ राज्ञो दशरथस्यान्तः पुरे सर्वसमृद्धने समायातं मुनिश्रेष्ठं राजा दशरथो ग्रहीत्। अहो मे भाग्यसम्पत्त्या संगतोऽद्य पुरोहितः प्राजापत्यो मुनिश्रेष्ठः परमानन्ददर्शनः। नमस्ते मुनिशार्दूला प्राजापत्य महाप्रभा। वसिष्ठ उवाच नरेन्द्रवत ते भाग्यं जातोऽसि तनुपुत्रवान् तेषामहं कुमाराणां नामकृत्यं सुखप्रदं तवाज्ञया विधास्यामि यद्गोप्यममरैरपि। अहो अमी प्रभोरंशा रामस्यामित तेजसः योऽसौ तव कुमाराणाम् अग्रणी राम एव सः। अस्य चत्वार एवांशाः ब्रह्मरूपाः सनातनाः वासुदेवः संकर्षणः प्रद्युम्नश्चानिरुद्धकः। चत्वार एते पुरुषाः स्वसकार्यविधायकाः धर्मरूपास्तु रामस्य पुरुषोत्तमरूपिणः। ततः संस्तात् संस्कारान् मन्त्रितान् विधिवर्त्मना नामानि चक्रे ब्रह्मर्षिः कोटिकल्पविदुत्तमः। वसिष्ठ उवाच रामः श्यामो हरिर्विष्णुः केशवः केशिनाशनः नारायणो माधवश्च श्रीधरो मधुसूदनः रावणारिः कंसनिहा वकी प्राणनिवर्तनः ताडकाहननोद्युक्तो विश्वामित्रप्रियः कृते वेदांगो यज्ञवाराहो धर्मज्ञो मेदिनीपतिः वासुदेवो रविन्दाक्षो गोविन्दो गोपतिः प्रभुः पद्माकान्तो विकुण्ठाभूः कीर्तिकन्या सुखप्रदः जानकी प्राणनाथश्च सीताविश्लेषनाशनः मुकुन्दो मुक्तिदाता च कौस्तुभी करुणाकरः खरदूषणनाशी च मारीच प्राणनाशकः सुबाहुमारणोत्साही पक्षिश्राद्धविधायकः विहङ्गपितृसम्बन्धी क्षणतुष्टो गतिप्रदः पूतना मातृगतिदो विनिवृत्ततृणानिलः पावनः परमानन्दः कालिन्दीजलकेलिकृत् सरयूजलकेलिश्च साकेतपुरदैवतः मथुरास्थाननिलयो विश्रुतात्मात्रयीस्तुतः कौन्तेयविजयोद्युक्तः सेतुकृत् सिन्धुगर्भवेत् सप्ततालप्रभेदी च महास्तिक्षेपणोद्धुरः कौशल्यानन्दनः कृष्णः किशोरीजनवल्लभः आभीरीवल्लभो वीरः कोटिकन्दर्पविग्रहः गोवर्धनगिरिप्राशी गोवर्धनगिरीश्वरः गोकुलेशोन्नजेशश्च सहजा प्राणवल्लभः भूलीलाकेलिसन्तोषी वामाकोटिप्रसादनः भिल्लपत्नीकृपासिन्धुः कैवर्तकरुणाकरः जाम्बवद्भक्तिदो भोक्ता जाम्बवत्यङ्गनापतिः सीताप्रियो रुक्मिणीशः कल्याणगुणसागरः भक्तप्रियो दाशरथिः कैटभारिः कृतोत्सवः कदम्बवनमध्यस्थः शिलासन्तारदायकः राघवो रघुवीरश्च हनुमत्सख्यवर्धनः
पीताम्बरोच्युतः श्रीमान् श्रीगोपीजनवल्लभः भक्तेष्टो भक्तिदाता च भार्गवद्विजगर्वजेत् कोदण्डरामः क्रोधात्मा लङ्काविजयपण्डितः कुम्भकर्णनिहन्ता च युवा कैशोरसुन्दरः वनमाली घनश्यामो गोचारणपराक्रमी काकपक्षधरो वेशो विटो धृष्टः शठः पतिः अनुकूलो दक्षिणश्च तारः कपटकोविदः अश्वमेधप्रणेता च राजा दशरथात्मजः राघवेन्द्रो महाराजः श्रीरामानन्दविग्रहः शत्रः शत्रकुलोत्तसो महातेजाः प्रतापवान् महासैन्यो महाचापो लक्ष्मणैकान्तसुप्रियः कैकेयी प्रणनिर्माता वीतराज्यो वनालयः चित्रकूटप्रियस्थानो मृगयाचारतत्परः किरातवेषः क्रूरात्मा पशुमांसैकभोजनः फलपुष्पकृताहारः कन्दमूलनिषेवणः पयोव्रतो विधानज्ञः सद्धर्मप्रतिपालकः गदाधरो यज्ञकर्ता श्राद्धकर्ता द्विजार्चकः पितृभक्तो मातृभक्तो बन्धुः स्वजनतोषकृत् मत्स्यः कूर्मो नृसिंहश्च वराहो वामनस्तथा रघुरामः परशुरामो बलरामो रमापतिः रामलिङ्गस्थापयिता शिवभक्तिपरायणः चण्डीपाठविधानवेत् अष्टमी व्रतकर्मज्ञो विजयादशमी प्रियः कपिसैन्यसमारम्भी सुग्रीवप्राणदः परः सूर्यवंशध्वजो धीरो ब्रह्मण्यो ब्राह्मणप्रियः ब्रह्मार्पणी ब्रह्महोता ब्रह्मकर्मविदुत्तमः ब्रह्मज्ञो ब्राह्मणाचारः कृतकृत्यः सनातनः सच्चिदानन्दरूपश्च निरीहो निर्विकारकः नित्याकारो निराधारो रामो रमयताम्बरः रकारादिर्मकारादिः रामः कैवल्यमङ्गलः सन्दर्भो संशयच्छेत्ता शेषशायी सतां गतिः पुरुषः पुरुषाकारः प्रमेयः पुरुषोत्तमः वशीधरो विहारज्ञो रसानन्दी जितस्मरः पूर्णातिथिविनोदी च वृन्दावनविलासकृत् रत्नकटकधरो वीरो मुक्ताहारविभूषणः नृत्यप्रियो नृत्यकरो नित्यसीताविहारवान् महालक्ष्मीदृढानन्दो प्रमोदवननायकः परप्रेमापरानन्दः परभक्तिस्वरूपकः अग्निरूपः कालरूपः प्रलयान्तमहानलः सुप्रसन्नः प्रसादात्मा प्रसन्नास्यः परः प्रभुः प्रीतिः प्रीतिमनः प्रीतिः शकटासुरभञ्जनः खट्वासुरवधोद्युक्तः कालरूपो दुरन्तकः हंसः स्मरसहस्रात्मा स्मरणीयो रुचिप्रदः पण्डा पण्डितमानी च वेदरूपः सरस्वती गुह्यार्थदो गुरुर्देवो मन्त्रज्ञो मन्त्रदीक्षितः योगज्ञो योगविन्नाथः स्वात्मयोगविशारदः अध्यात्मशास्त्रसारज्ञो रसरूपो रसात्मकः शृङ्गारवेशो मदनो मानिनी मानवर्धनः चन्दनद्रवसशीतश्चन्दनद्रवलेपनः श्रीवत्सलाञ्छनः श्रीमान् मानी मानुषविग्रहः करणं कारणं कर्ता धारो विधरणोधरः धरित्रीधरणो धीरः त्र्यधीशः सत्यवाक्प्रियः सत्यकृत्सत्रकर्ता च कर्मी कर्मविवर्धनः कार्मुकी विशीखी च शक्तिधरो विजयदायकः ऊर्ध्वस्वरो बलिजिष्णुर्लङ्केशप्राणनाशकः शिशुपालप्रहन्ता च दन्तवक्त्रविनाशनः परमोत्साहनो सह्यः
कलिदोषविनाशनः जरासन्धमहायोद्धा निह किञ्चन जनप्रियः द्वारकास्थाननिर्माता मथुरावासशून्यकृत् काकुत्स्थो विनयी वाग्मी मनस्वी दक्षिणाप्रदः प्राच्यवाची प्रतीच्युक्त दक्षिणो भूरि दक्षिणः दक्षयज्ञसमानेता विश्वकेलिः सुरार्चितः देवाधिपो दिवो दासो दिवास्वापि दिवाकरः कमलाक्षः कृपावासो द्विजपत्नी मनोहरः विभीषणः शरण्यश्च शरणं परमागतिः चाळूरबलनिर्माथी महामातङ्गनाशनः बद्धकक्षो महामल्ली मल्लयुद्धविशारदः अप्रमेयः प्रमेयात्मा प्रमाणात्मा सनातनः मर्यादावतरो विज्ञो मर्यादा पुरुषोत्तमः महाक्रतुविधानज्ञः क्रतुकर्मा क्रतुप्रियः वृषस्कन्धो वृषस्कन्दो वृषध्वज महासखः चक्रीशारङ्गी गदापाणिः शङ्खभृत् सुस्मिताननः योगध्यानी योगगम्यो योगाचार्यो दृढासनः जिताहारो मिताहारः परः दिग्जयोद्धुरः सुपर्णासन संस्थाता गजाभो गजमोक्षणः गजगामी ज्ञानगम्यो भक्तिगम्यो भयापः भगवान् सुमहेश्वर्यः परमः परमामृतः स्वानन्दी सच्चिदानन्दी नन्दिग्रामनिकेतनः वरहोत्तंसः कलाकान्तः कालरूपः कलाकरः कमनीयः कुमाराभो मुचुकुन्दगतिप्रदः मुक्तिभूरिफलाकारः कारुण्यधृतविग्रहः भूलीलारमणोद्युक्तः शतधाकृतविग्रहः रसास्वादी रसानन्दी रसातलविनोदकृत् अप्रतर्क्यः पुनीतात्मा विनीतात्मा विधानवेत् भुज्युः सभाजनः सभ्यः पण्डः पण्डुर्विपण्यजः चर्षणी उत्कटो वीतो वित्तदः सविताविता विभवो विविधाकारो रामः कल्याणसागरः सीता स्वयंवरोद्युक्तो हरकार्मुकभञ्जनः रावणोन्मादशमनः सीताविरहकातरः कुमारकुशलः कामः कामदः कोटिवर्धनः दुर्योधनमहावैरी युधिष्ठिरहितप्रदः द्रौपदी चीरविस्तारी कुन्ती शोकनिवारणः गान्धारी शोकसन्तानः कृपाकोमलमानसः चित्रकूटकृतावासो गङ्गासलिलपावनः ब्रह्मचारी सदाचारः कमलाकेलिभाजनः दुरासदः कलहकृत् कलिः कलिविनाशनः ब्रह्मचारी दण्डछत्री पुस्तकी कृष्णमेखलः दण्डकारण्यमध्यस्थः पञ्चवट्यालयस्थितः परिणामजयानन्दी नन्दिग्रामसुखप्रदः इन्द्रारिमानमथनो बद्धदक्षिणसागरः शैलसेतुविनिर्माता कपिसैन्यमहीपतिः रथारूढो गजारूढो हयारूढो महाबले निषङ्गी कवची खड्गी खलगर्वनिवर्हणः वेदान्तविज्ञो विज्ञानी जानकी ब्रह्मदर्शनः लङ्काजेता विमानस्थो नागपाशविमोचकः अनन्तकोटिगणभूः कल्याणः केलिनीपतिः दुर्वासा पूजनपरो वनवासी महाजवः सुस्मयः सुस्मितमुखः कालिया हि फणानटः विभुरविषहरो वत्सो वत्सासुरविनाशनः वृषप्रमथनो वेत्ता मरीचिर्मुनिरङ्गिराः वसिष्ठो द्रोणपुत्रश्च द्रोणाचार्यो रघुत्तमः रघुवर्यो दुःखहन्ता वनधावनसस्रमः भिल्लग्रामनिवासी च भिल्लभिल्लिहितप्रदः रामो रविकुलोत्तंसः
पृश्निगर्भो महामणिः यशोदाबन्धनप्राप्तो यमलार्जुनभञ्जनः दामोदरो दुराराध्यो दूरगः प्रियदर्शनः मृत्तिकाभक्षणक्रीडो ब्रह्माण्डावलिविग्रहः बाललीलाविनोदी च रतिलीलाविशारदः वसुदेवसुतः श्रीमान् भव्यो दशरथात्मजः वलिप्रियो वालिहन्ता विक्रमी केसरीकरी सनिग्रहफलानन्दी सनिग्रहनिवारणः सीतावामाङ्गसंश्लिष्टः कमलापाङ्गवीक्षितः स्यमन्तपञ्चकस्थायी भृगुवंशमहायशाः अनन्तो नन्दमाता च रामो राजीवलोचनः इत्येवं नाम साहस्रं राजेन्द्रतनयस्य ते यः पठेत् प्रातरुत्थाय धौतपादः शुचिव्रतः स याति रामसायुज्यं भुक्त्वान्ते केवलं पदं न यत्र त्रिगुणग्रासो न माया न स्मयो मदः तद्याति विरजं स्थानं रामनामानुकीर्तयन् न ते पुत्रस्य नामानि संख्यातुमहमीश्वरः संक्षेपेण तु यत् प्रोक्तं तन्मात्रमवधारय यावन्ति सन्ति रूपाणि विष्णोरमिततेजसः तावन्ति तव पुत्रस्य परब्रह्मस्वरूपिणः पाञ्चभौतिकमेतद्धि विश्वं समुपधारय ततः परं परब्रह्म विद्धि रामं सनातनं नश्वरं सकलं दृश्यं रामं ब्रोमः सनातनम् एतद्धि तव पुत्रत्वं प्राप्तो रामः परात्परः सद्वेदैरपि वेदान्तैर्नेति नेतीति गीयते तमेव जलदश्यामं रामं भावय भावय य एतत्पठते नित्यं रामसाहस्रकं विभो स याति परमां मुक्तिं रामकैवल्यरूपिणीं मा शङ्किष्ठा नराधीशः श्रीरामरसिकस्य च अनन्तकोटिरूपाणि रामस्तेषां विभावकः त्रैलोक्यमेतदखिलं रामवीर्ये प्रतिष्ठितं विजानन्ति नराः सर्वे नास्य रूपं च नाम च य एतस्मिन् महाप्रीतिं कलयिष्यन्ति मानवाः त एव धन्या राजेन्द्र नान्ये स्वजनदूषकाः ब्रह्मोवाच अथ त्रयोदशतमे दिने नाम विघित्सया कुमाराणां सुजनुषां परमायुश्चिकीर्षया वसिष्ठो वंशपौरौधाः मुदा युक्तः समाययौ राज्ञो दशरथस्यान्तः पुरे सर्वसमृद्धने समायातं मुनिश्रेष्ठं राजा दशरथो ग्रहीत् अहो मे भाग्यसम्पत्त्या संगतोऽद्य पुरोहितः प्राजापत्यो मुनिश्रेष्ठः परमानन्ददर्शनः नमस्ते मुनिशार्दूला प्राजापत्यमहाप्रभा वसिष्ठ उवाच नरेन्द्रवत ते भाग्यं जातोऽसि तनुपुत्रवान् तेषामहं कुमाराणां नामकृत्यं सुखप्रदं तवाज्ञया विधास्यामि यद्गोप्यममरैरपि अहो अमी प्रभोरंशा रामस्यामिततेजसः योऽसौ तव कुमाराणाम् अग्रणी राम एव सः अस्य चत्वार एवांशाः ब्रह्मरूपाः सनातनाः वासुदेवः संकर्षणः प्रद्युम्नश्चानिरुद्धकः चत्वार एते पुरुषाः स्वसकार्यविधायकाः धर्मरूपास्तु रामस्य पुरुषोत्तमरूपिणः ततः संस्तात् संस्कारान् मन्त्रितान् विधिवर्त्मना नामानि चक्रे ब्रह्मर्षिः कोटिकल्पविदुत्तमः वसिष्ठ उवाच रामः श्यामो हरिर्विष्णुः केशवः केशिनाशनः नारायणो माधवश्च
श्रीधरो मधुसूदनः रावणारिः कंसनिहा वकी प्राणनिवर्तनः ताडकाहननोद्युक्तो विश्वामित्रप्रियः कृते वेदांगो यज्ञवाराहो धर्मज्ञो मेदिनीपतिः वासुदेवो रविन्दाक्षो गोविन्दो गोपतिः प्रभुः पद्माकान्तो विकुण्ठाभूः कीर्तिकन्या सुखप्रदः जानकी प्राणनाथश्च सीता विश्लेषनाशनः मुकुन्दो मुक्तिदाता च कौस्तुभी करुणाकरः खरदूषणनाशी च मारीच प्राणनाशकः सुबाहुमारणोत्साही पक्षिश्राद्धविधायकः विहङ्गपितृसम्बन्धी क्षणतुष्टो गतिप्रदः पूतना मातृगतिदो विनिवृत्ततृणानिलः पावनः परमानन्दः कालिन्दीजलकेलिकृत् सरयूजलकेलिश्च साकेतपुरदैवतः मथुरास्थाननिलयो विश्रुतात्मात्रयीस्तुतः कौन्तेयविजयोद्युक्तः सेतुकृत्सिन्धुगर्भवेत् सप्ततालप्रभेदी च महास्तिक्षेपणोद्धुरः कौशल्यानन्दनः कृष्णः किशोरीजनवल्लभः आभीरीवल्लभो वीरः कोटिकन्दर्पविग्रहः गोवर्धनगिरिप्राशी गोवर्धनगिरीश्वरः गोकुलेशोन्नजेशश्च सहजा प्राणवल्लभः भूलीलाकेलिसन्तोषी वामाकोटिप्रसादनः भिल्लपत्नीकृपासिन्धुः कैवर्तकरुणाकरः जाम्बवद्भक्तिदो भोक्ता जाम्बवत्यङ्गनापतिः सीताप्रियो रुक्मिणीशः कल्याणगुणसागरः भक्तप्रियो दाशरथिः कैटभारिः कृतोत्सवः कदम्बवनमध्यस्थः शिलासन्तारदायकः राघवो रघुवीरश्च हनुमत्सख्यवर्धनः पीताम्बरोच्युतः श्रीमान् श्रीगोपीजनवल्लभः भक्तेष्टो भक्तिदाता च भार्गवद्विजगर्वजेत् कोदण्डरामः क्रोधात्मा लङ्काविजयपण्डितः कुम्भकर्णनिहन्ता च युवा कैशोरसुन्दरः वनमाली घनश्यामो गोचारणपराक्रमी काकपक्षधरो वेशो विटो धृष्टः शठः पतिः अनुकूलो दक्षिणश्च तारः कपटकोविदः अश्वमेधप्रणेता च राजा दशरथात्मजः राघवेन्द्रो महाराजः श्रीरामानन्दविग्रहः शत्रः शत्रकुलोत्तसो महातेजाः प्रतापवान् महासैन्यो महाचापो लक्ष्मणैकान्तसुप्रियः कैकेयी प्रणनिर्माता वीतराज्यो वनालयः चित्रकूटप्रियस्थानो मृगयाचारतत्परः किरातवेषः क्रूरात्मा पशुमांसैकभोजनः फलपुष्पकृताहारः कन्दमूलनिषेवणः पयोव्रतो विधानज्ञः सद्धर्मप्रतिपालकः गदाधरो यज्ञकर्ता श्राद्धकर्ता द्विजार्चकः पितृभक्तो मातृभक्तो बन्धुः स्वजनतोषकृत् मत्स्यः कूर्मो नृसिंहश्च वराहो वामनस्तथा रघुरामः परशुरामो बलरामो रमापतिः रामलिङ्गस्थापयिता शिवभक्तिपरायणः चण्डीपाठविधानवेत् अष्टमी व्रतकर्मज्ञो विजयादशमी प्रियः कपिसैन्यसमारम्भी सुग्रीवप्राणदः परः सूर्यवंशध्वजो धीरो ब्रह्मण्यो ब्राह्मणप्रियः ब्रह्मार्पणी ब्रह्महोता ब्रह्मकर्मविदुत्तमः ब्रह्मज्ञो ब्राह्मणाचारः कृतकृत्यः सनातनः सच्चिदानन्दरूपश्च निरीहो निर्विकारकः
नित्याकारो निराधारो रामो रमयताम्बरः रकारादिर्मकारादिः रामः कैवल्यमङ्गलः सन्दर्भो संशयच्छेत्ता शेषशायी सतां गतिः पुरुषः पुरुषाकारः प्रमेयः पुरुषोत्तमः वशीधरो विहारज्ञो रसानन्दी जितस्मरः पूर्णातिथिविनोदी च वृन्दावनविलासकृत् रत्नकटकधरो वीरो मुक्ताहारविभूषणः नृत्यप्रियो नृत्यकरो नित्यसीताविहारवान् महालक्ष्मीदृढानन्दो प्रमोदवननायकः परप्रेमा परानन्दः परभक्तिस्वरूपकः अग्निरूपः कालरूपः प्रलयान्तमहानलः सुप्रसन्नः प्रसादात्मा प्रसन्नास्यः परः प्रभुः प्रीतिः प्रीतिमनः प्रीतिः शकटासुरभञ्जनः खट्वासुरवधोद्युक्तः कालरूपो दुरन्तकः हंसः स्मरसहस्रात्मा स्मरणीयो रुचिप्रदः पण्डा पण्डितमानी च वेदरूपः सरस्वती गुह्यार्थदो गुरुर्देवो मन्त्रज्ञो मन्त्रदीक्षितः योगज्ञो योगविन्नाथः स्वात्मयोगविशारदः अध्यात्मशास्त्रसारज्ञो रसरूपो रसात्मकः शृङ्गारवेशो मदनो मानिनी मानवर्धनः चन्दनद्रवसशीतश्चन्दनद्रवलेपनः श्रीवत्सलाञ्छनः श्रीमान् मानी मानुषविग्रह करणं कारणं कर्ता धारो विधरणोधरः धरित्रीधरणो धीरः त्र्यधीशः सत्यवाक्प्रियः सत्यकृत्सत्रकर्ता च कर्मी कर्मविवर्धनः कार्मुकी विशीखी च शक्तिधरो विजयदायकः ऊर्ध्वस्वरो बलिजिष्णुर्लङ्केशप्राणनाशकः शिशुपालप्रहन्ता च दन्तवक्त्रविनाशनः परमोत्साहनोत्सह्यः कलिदोषविनाशनः जरासन्धमहायोद्धा निः किञ्चन जनप्रियः द्वारकास्थाननिर्माता मथुरावासशून्यकृत् काकुत्स्थो विनयी वाग्मी मनस्वी दक्षिणाप्रदः प्राच्यवाची प्रतीच्युक्ता दक्षिणो भूरि दक्षिणः दक्षयज्ञसमानेता विश्वकेलिः सुरार्चितः देवाधिपो दिवो दासो दिवास्वापि दिवाकरः कमलाक्षः कृपावासो द्विजपत्नी मनोहरः विभीषणः शरण्यश्च शरणं परमागतिः चाळूरबलनिर्माथी महामातङ्गनाशनः बद्धकक्षो महामल्ली मल्लयुद्धविशारदः अप्रमेयः प्रमेयात्मा प्रमाणात्मा सनातनः मर्यादावतरो विज्ञो मर्यादापुरुषोत्तमः महाक्रतुविधानज्ञः क्रतुकर्मा क्रतुप्रियः वृषस्कन्धो वृषस्कन्दो वृषध्वजमहासखः चक्रीशारङ्गी गदापाणिः शङ्खभृत्सुस्मिताननः योगध्यानी योगगम्यो योगाचार्यो दृढासनः जिताहारो मिताहारः परहा दिग्जयोद्धुरः सुपर्णासनसंस्थाता गजाभो गजमोक्षणः गजगामी ज्ञानगम्यो भक्तिगम्यो भयापः भगवान् सुमहेश्वर्यः परमः परमामृतः स्वानन्दी सच्चिदानन्दी नन्दिग्रामनिकेतनः वरहोत्तंसः कलाकान्तः कालरूपः कलाकरः कमनीयः कुमाराभो मुचुकुन्दगतिप्रदः मुक्तिभूरिफलाकारः कारुण्यधृतविग्रहः भूलीलारमणोद्युक्तः शतधाकृतविग्रहः रसास्वादी रसानन्दी रसातलविनोदकृत् अप्रतर्क्यः पुनीतात्मा विनीतात्मा विधानवेत् भुज्युः सभाजनः सभ्यः
पंडः पंडुर्विपण्यजः चर्षणी उत्कटो वीतो वित्तदः सविताविता विभवो विविधाकारो रामः कल्याणसागरः सीता स्वयंवरोद्युक्तो हरकार्मुकभञ्जनः रावणोन्मादशमनः सीताविरहकातरः कुमारकुशलः कामः कामदः कोटिवर्धनः दुर्योधनमहावैरी युधिष्ठिरहितप्रदः द्रौपदी चीरविस्तारी कुन्ती शोकनिवारणः गान्धारी शोकसन्तानः कृपाकोमलमानसः चित्रकूटकृतावासो गङ्गासलिलपावनः ब्रह्मचारी सदाचारः कमलाकेलिभाजनः दुरासदः कलहकृत् कलिः कलिविनाशनः ब्रह्मचारी दण्डछत्री पुस्तकी कृष्णमेखलः दण्डकारण्यमध्यस्थः पञ्चवट्यालयस्थितः परिणामजयानन्दी नन्दिग्रामसुखप्रदः इन्द्रारिमानमथनो बद्धदक्षिणसागरः शैलसेतुविनिर्माता कपिसैन्यमहीपतिः रथारूढो गजारूढो हयारूढो महाबले निषङ्गी कवची खड्गी खलगर्वनिवर्हणः वेदान्तविज्ञो विज्ञानी जानकी ब्रह्मदर्शनः लङ्काजेता विमानस्थो नागपाशविमोचकः अनन्तकोटिगणभूः कल्याणः केलिनीपतिः दुर्वासा पूजनपरो वनवासी महाजवः सुस्मयः सुस्मितमुखः कालिया हि फणानटः विभुरविषहरो वत्सो वत्सासुरविनाशनः वृषप्रमथनो वेत्ता मरीचिर्मुनिरङ्गिराः वसिष्ठो द्रोणपुत्रश्च द्रोणाचार्यो रघुत्तमः रघुवर्यो दुःखहन्ता वनधावनसस्रमः भिल्लग्रामनिवासी च भिल्लभिल्लिहितप्रदः रामो रविकुलोत्तंसः कृष्णिगर्भो महामणिः यशोदाबन्धनप्राप्तो यमलार्जुनभञ्जनः दामोदरो दुराराध्यो दूरगः प्रियदर्शनः मृत्तिकाभक्षणक्रीडो ब्रह्माण्डावलिविग्रहः बाललीलाविनोदी च रतिलीलाविशारदः वसुदेवसुतः श्रीमान् भव्यो दशरथात्मजः वलिप्रियो वालिहन्ता विक्रमी केसरीकरी सनिग्रहफलानन्दी सनिग्रहनिवारणः सीतावामाङ्गसंश्लिष्टः कमलापाङ्गवीक्षितः स्यमन्तपञ्चकस्थायी भृगुवंशमहायशाः अनन्तो नन्दमाता च रामो राजीवलोचनः इत्येवं नाम साहस्रं राजेन्द्रतनयस्य ते यः पठेत् प्रातरुत्थाय धौतपादः शुचिव्रतः स याति रामसायुज्यं भुक्त्वान्ते केवलं पदं न यत्र त्रिगुणग्रासो न माया न स्मयो मदः तद्याति विरजं स्थानं रामनामानुकीर्तयन् न ते पुत्रस्य नामानि सङ्ख्यातुमहमीश्वरः संक्षेपेण तु यत् प्रोक्तं तन्मात्रमवधारय यावन्ति सन्ति रूपाणि विष्णोरमिततेजसः तावन्ति तव पुत्रस्य परब्रह्मस्वरूपिणः पाञ्चभौतिकमेतद्धि विश्वं समुपधारय ततः परं परब्रह्म विद्धि रामं सनातनं नश्वरं सकलं दृश्यं रामं ब्रोमः सनातनम् एतद्धि तव पुत्रत्वं प्राप्तो रामः परात्परः सद्वेदैरपि वेदान्तैर्नेति नेतीति गीयते तमेव जलदश्यामं रामं भावय भावय य एतत्पठते नित्यं रामसाहस्रकं विभो स याति परमां मुक्तिं रामकैवल्यरूपिणीं मा शङ्किष्ठा नराधीशः श्रीरामरसिकस्य च अनन्तकोटिरूपाणि
रामस्तेषां विभावकः त्रैलोक्यमेतदखिलं रामवीर्ये प्रतिष्ठितं विजानन्ति नराः सर्वे नास्य रूपं च नाम च य एतस्मिन् महाप्रीतिं कलयिष्यन्ति मानवाः त एव धन्या राजेन्द्र नान्ये स्वजनदूषकाः। श्रीभुशुण्डी रामायणान्तर्गतं ब्रह्मभुशुण्डी-संवादे वसिष्ठकृतं रामसहस्रनामस्तोत्रम् श्रीरामचन्द्रार्पणमस्तु। ओं श्रीरामचन्द्राय नमः।